धाना असुरा रक्षा कंस पिशाचा यक्षा सिद्धा सैषा सत्वरज समागम सैषा प्रजापतीन्द्र मनवः सैषा ग्रह नक्षत्र ज्योतिगम शिखला काष्ठादि काल स्वरूपिणी तामहं प्रणव नित्यं तापापहारिणीं देवीं भुक्ति मुक्ति प्रदायिनीं अनंतां विजयां सुखां शरण्यां शिवदां शिवां यदीकार संयुक्तं विधिहोत्र समन्वितं मध्येन्दुलसितं देव्याः बीजं सर्वार्थसाधकम् एवमेकाक्षरं मन्त्रं यतय सुतचेतसः ध्यायन्ते परमानन्दमया ज्ञानामुरादयः वाङ्माया ब्रह्मभूतस्मादष्टमत्व समन्वितं सूर्यो वामस्रोत्रबिन्दुः संयुक्तष्टातृतीयकः नारायणेन संयुक्तो वायुश्चादर समितः विचेर्नवाणकोणस्या महदानन्ददायकः मृत्पुण्डरीकमध्यस्थां प्रातः सूर्यसमप्रभां भासां सौम्यां वरदाभयान्तकां विनेत्रागं रक्तवसनां भक्तगामदुःखां भजे नमामि त्वामहं देवी महाभयविनाशिनीं महादुर्गप्रशमनीं महाकारुण्यरूपिणीं यस्याः स्वरूपं ब्रह्मादयो न जानन्ति तस्मादुच्यते ज्ञेया यस्यान्तो न विद्यते तस्मादुच्यते अनन्ता यस्याः ग्रहणं नोपलभ्यते तस्मादुच्यते अलक्ष्या यस्याः जननं नोपलभ्यते तस्मादुच्यते अजा एकैव सर्वत्र प्रवर्तते तस्मादुच्यते एका एकैव विश्वरूपिणी तस्मादुच्यते अनैका अत एवोच्यते ज्ञेयानन्ता अलक्ष्यैकानैकेति मन्त्राणां मातृका देवी शब्दानां ज्ञानरूपिणी ज्ञानानां चिन्मयातीता शून्यानां शून्यसाक्षिणीं यस्याः परतरं नास्ति सैषा दुर्गा